सुन्दरकाण्ड दशमस्सर्गः मण्डोदरी दर्शनम्। तत्र दिव्योपमं मुख्यं स्फाटिकं रत्नभूषितम् अवेक्षमाणो हनुमान् ददर्श शयनासनं दान्तकाञ्चनचित्राङ्गैर्वैडूर्यैश्च वरासनैः महार्हस्तरुणोपेतैरुपपन्नं महाधनैः तस्य चैकतमे देशे सौग्र्यमाला विभूषितं ददर्श पाण्डरं छत्रं ताराधिपतिसन्निभं जातरूपपरिक्षिप्तं चित्रभानुसमप्रभम् अशोकमालाविततं ददर्श परमासनं वालव्यजनहस्ताभिर्विज्यमानं समन्ततः गन्धैश्च विविधैर्जुष्टं वरधूपेन धूपितं परमास्तरणास्तीर्णं माविकाजिनसंवृतं दामभिर्वरमाल्यानां समन्तादुपशोभितं तस्मिन् जीमूतसङ्काशं प्रदीप्तोत्तमकुण्डलं लोहिताक्षं महाबाहुं महराजतवाससं लोहितेनानुलिप्ताङ्गं चन्दनेन सुगन्धिना सन्ध्यारक्तमिवाकाशे तोयदं सतटिद्गणं वृतमाभरणैर्दिव्यैः सुरूपं कामरूपिणं सवृक्षवनगुल्माढ्यं प्रसुप्तामिव मन्दरं क्रीडितोपरतं रात्रौ वराभरणभूषितं प्रियं राक्षसकन्यानां राक्षसानां सुखावहं पीत्वाप्योपरतं चापि ददर्श स महाकपिः भास्वरे शयने वीरं प्रसुप्तं राक्षसाधिपं निःश्वसन्तं यथा नागं रावणं वानरर्षभः आसाद्य परमोद्विग्नः सोपासर्पत् सुभीतवत् अतः रोहणमासाद्य वेदिकान्तारमाश्रितः क्षीबं राक्षसशार्दूलं प्रेक्षते स्म महाकपिः शुशुभे राक्षसेन्द्रस्य स्वपतः शयनोत्तमं गन्धहस्तिनि संविष्टे यथा प्रस्रवणं महत् काञ्चनाङ्गद नद्दौ च ददर्श स महात्मनः विक्षिप्तो राक्षसेन्द्रस्य भुजाविन्द्रध्वजोपमौ ऐरावतविषाणाग्रैरापीडनकृतव्रणौ वज्रोल्लिखितपीनांसौ विष्णुचक्रपरीक्षितौ पीनौ समसुजातांसौ सङ्गतौ बलसंयुतौ सुलक्षणानखाङ्गुष्टौ स्वङ्गुलीयकलक्षितौ संहतौ परिघाकारावृत्तौ करिकरोपमौ विक्षिप्तौ शयने शुभ्रे पञ्चशीर्षा विवोरगौ शशक्ता जलकल्पेन सुशीतेन सुगन्धिना चन्दनेनापरार्ध्येन स्वनुलिप्तौ स्वलङ्कृतौ उत्तमस्त्रीविमृदितौ गन्धोत्तमनिषेवितौ यक्षपन्नगगन्धर्वा देवदानवराविणौ ददर्शा सा कपिस्तस्या बाहू शयनसंस्थितौ मन्दरस्यान्तरे सुप्तौ महाहीरुषिताविव ताभ्यां सा परिपूर्णाभ्यां भुजाभ्यां राक्षसेश्वरः शुशुभे चलसङ्काशः शृङ्गाभ्यामिव मन्दरः ज्योतापुन्नागसुरभिर्बकुलोत्तमसंयुतः मृष्टान्नरससंयुक्तः पानगन्धपुरःसरः तस्य राक्षससिंहस्य निश्चक्राममहामुखात् शयानस्याविनिश्वासः पूरयन्निव तद्गृहं मुक्तामणिविचित्रेण काञ्चनेन विराजितं मुकुटेनापवृत्तेन कुण्डलोज्ज्वलिताननं रक्तचन्दनदिग्धेन तथा हारेण शोभिना पीनायता विशालेन वक्षसाभिविराजितं पाण्डरेण पविद्धेन क्षौमेणाक्षतचेक्षणं
महार्हेणासु संवीतं पीतेनोत्तमवाससा माशराशिप्रक्तिकाशं निःश्वसन्तं भुजङ्गवत् गाङ्गे महतितो यान्ते प्रसुप्तमिव कुञ्जरम् चतुर्भिः काञ्चनैर्दीप्तैः दीप्यमानचतुर्दिशं प्रकाशीकृतसर्वाङ्गं मेघं विद्युद्गणैरिव पादमूलगताश्चान्या ददर्शासु महात्मनः पत्नी सा भार्यस्या तस्य रक्षः पतेर्गृहे शशिप्रकाशवदनाश्चारुकुण्डलभूषिताः आम्लानामाल्याभरणा ददर्श हरियोथपः धृत्तवादित्रकुशला राक्षसेन्द्रभुजङ्गकाः वराभरणधारिण्यो निषण्णा ददृशे हरिः वज्रवैडूर्यगर्भाणि श्रवणान्तेषु योषितां ददर्श तापनीयानि कुण्डलान्यङ्गदानि च तासां चन्द्रोपमैर्वक्त्रैः शुभैर्ललितकुण्डलैः विराजा विमानं तन्नभस्तारागणैरिव मदव्यायामखिन्नास्ता राक्षसेन्द्रस्य योषितः तेष्ववकाशेषु प्रसुप्तास्तनुमध्यमाः अङ्गहारैस्तथैवान्या कोमलैर्नृत्यशालिनी विन्यस्ता शुभसर्वाङ्गी प्रसुप्ता वरवर्णिनी काचिद्वीणां परिष्वज्य प्रसुप्ता सम्प्रकाशते महानदी प्रकीर्णे वा नलिनी पोतमाश्रिता अन्या कक्षगतेनैव मड्डुकेनासिते क्षणा प्रसुप्तभामिनी भाति बालपुत्रैव वत्सला पटहं चारु सर्वाङ्गी पीड्याशेते शुभस्तनी चिरस्य रमणं लब्ध्वा परिष्वज्येव भामिनी काचिद्वंशं परिष्वज्या सुप्ता कमललोचना रहः प्रियतमं गृह्या सकामेव च कामिनी विपञ्चीं परिगृह्यान्या नियता नृत्तशालिनी निद्रावशमनुप्राप्ता सह कान्तेव भामिनी अन्या कनकसङ्काशैः मृदुपीनैर्मनोरमैः मृदङ्गं परिपीड्याङ्गैः प्रसुप्ता मत्तलोचना भुजपार्श्वान्तरस्तेन कक्षगेन कृशोदरी पणवेनानिहा सहानिन्द्या सुप्ता मदकृताश्रमा डिण्डिमं परिगृह्यान्या तथैवासक्तडिण्डिमा प्रसुप्ता तरुणं वत्समुपगुह्येव भामिनी काचिदाडम्बरं नारी भुजसंयोगपीडितं कृत्वा कमलपत्राक्षी प्रसुप्ता मदमोहिता कलशीमपविध्यान्या प्रसुप्ता भाति भामिनी वसन्ते पुष्पशबला मालेवा परिवर्जिता पाणिभ्यां चाकुचौ काचित् सुवर्णकलशोपमौ उपगुह्याबला सुप्ता निद्राबलपराजिता अन्या कमलपत्राक्षी पूर्णेन्दुसदृशानना अन्यमालिङ्ग्यशुश्रोणीं प्रसुप्ता मदविह्वला आतोद्यानि विचित्राणि परिष्वज्या परास्त्रियः निपीड्य चुकुचैः सुप्ताः कामिन्यः कामुकानिव तासमेकान्तविन्यस्ते शयनां शयने शुभे ददर्श रूपसम्पन्नामपरां सा कपिः श्रियम् मुक्तामणिसमायुक्तैः भूषणैः सुविभूषितां विभूषयन्तीमिव तत् स्वश्रिया भवनोत्तमं गौरीं कनकवर्णाङ्गीं मिष्टामन्तःपुरेश्वरीं कपिर्मन्दोदरी तत्र शयानां चारुरूपिणीं सतां दृष्ट्वा महाबाहुर्भूषितां मारुतात्मजः तर्कयामास सीतेति रूपयौवनसम्पदा हर्षेण महता युक्तो ननन्दहरियोथपः आस्फोटयामास चुचुम्बपुच्छं ननन्दचक्रीडजगौ जगाम स्तम्भानरोहन्निपपात भूमौ निदर्शयन् स्वां प्रकृतिं कपीनाम्
ॐ तत्सदिति श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे मन्दोदरी दर्शनं नाम दशमः सर्गः। अथ एकादशः सर्गः। पानभूमिविजयः। अवधूय च तां बुद्धिं बभूवावस्थितस्तदा जगामा चापरां चिन्तां सीतां प्रति महाकपिः। न रामेणावियुक्ता सा स्वप्तुमर्हति भामिनी। न भोक्तुं नाप्यलङ्कर्तुं न पानामुपसेवितुं नान्यं नरमुपस्थातुं सुराणामपि चेश्वरं न हि रामसमः कश्चिद् विद्यते त्रिदशेष्वपि अन्ये यामिति निश्चित्या पानभूमौ चचारसः क्रीडतेनापराः क्लान्ता गीतेना च तथा पराः नृत्येन चापराः क्लान्ताः पानविग्रहतास्तथा मुरोजेषु मृदङ्गेषु पीठिकासु च संस्थिताः तथा स्तरणमुख्येषु संविष्टाश्चापरा स्त्रियः अङ्गनानां सहस्रेण भूषितेन विभूषणैः रूपसंलापशीलेन युक्तगीतार्थभाषिणा देशकालाभियुक्तेन युक्तवाक्याभिधायिनी रताभिरतसंसुप्तं ददर्शा हरियोथपः अन्यत्रापि वरस्त्रीणां रूपसंलापशालिनां सहस्रं युवतीनां तो प्रसुप्तं स ददर्शः देशकालाभियुक्तं तो युक्तवाक्याभिधायि च तासां मध्ये महाबाहुः शुशुभे राक्षसेश्वरः गोष्ठे महति मुख्यानां गवां मध्ये यथा वृषः स राक्षसेन्द्रशुशुभे ताभिः परिवृतः स्वयं करेणोभिर्यथारण्ये परिकीर्णो महाद्विपः सर्वकामैरुपेतां चापानभूमिं महात्मनः ददर्श कपिशार्दूलास्तस्य रक्षः पते गृहे मृगाणां महिषाणां च वराहाणां च भागशः तत्रान्यस्तानि मांसानि पानभूमौ ददर्शसः रौक्मेषु च विशालेषु भाजनेष्वर्धभक्षितान् ददर्श कपिशार्दूलो मयूरान् कुक्कटांस्तथा वराहावाध्रीणसकान् दधे सौवर्चलायुतान् शल्यान् मृगमयूरांशा हनुमानन्ववैक्षत क्रकरान् विविधान् सिद्धां शकोरानर्धभक्षितान् महिषानेकशल्यांशा छागांशा कृतनिष्ठितान् लेह्यानोच्चावचान् पेयान् भोज्यानि विविधानि च तथां लवणनोत्तंसैः विविधैरागषाढवैः हरनोपुरकेयोरैरपविद्धैर्महाधनैः पानाभानाविक्षिप्तैः फलैश्च विविधैरपि कृता पुष्पोपहारा भोरधिकं पुष्यते श्रियं तत्र तत्र च विन्यस्तैः सुश्लिष्टैः शयनासनैः पानभूमिर्विना वह्निं प्रदीप्तेवोपलक्ष्यते बहुप्राकारैर्विविधैः वरसंस्कारसंस्कृतैः मांसैः कुशलसंयुक्तैः पानभूमिगतैः पृथक् दिव्याः प्रपन्ना विविधाः सुराकृतसुराप अपि शर्करासवमाध्वीकामुपपुष्पा सवफलासवाः वासचूर्णैश्च विविधैः दृष्टास्तैस्थैः पृथक् पृथक् सन्तता शुशुभे भूमिर्माल्यैश्च बहुसंस्थितैः हिरण्मयैश्च विविधैः भाजनैः स्फाटिकैरपि जाम्बोनदामयैश्चान्यैः करकैरभिसंवृता राजतेषु च कुम्भेषु जाम्बोनदमयेषु च पानश्रेष्ठं तथा भूरि कपिस्तत्र ददर्शसः सोपश्यच्छातकुम्भानि शीधोर्मणिमयानि च राजतानि च पूर्णानि भाजनानि महाकपिः क्वचिदर्धावशेषेण क्वचित् पीतानि सर्वशः क्वचिन्यैव प्रपीतानि पानानि
स ददर्शसः क्वचिद्भक्ष्यांशविविधान् क्वचित् पानानि भागशः क्वचिदन्नावशेषाणि पश्यन् वै विचचारः क्वचित् प्रभिन्नकरकैः क्वचिदालोलितैर्घटैः क्वचित् सम्पृक्तमाल्यानि मूलानि च फलानि च शयनान्यत्र नारीणां शुभ्राणि बहुधा पुनः परस्परं समाश्लिष्या काश्चित् सुप्तावराङ्गनाः काचिच्छावस्त्रमन्यस्याः स्वपन्त्याः परिधाय च आहृत्या चाबलाः सुप्ता निद्राबलपराजिताः तासामुच्छ्वासवातेन वक्त्रं माल्यं च गात्रजं नात्यर्थं स्पन्दते चित्रं प्राप्य मन्दमिवानिलं चन्दनस्य च शीतस्याशीधोर्मधुरसस्य च विविधस्य च माल्यस्याधूपस्य विविधस्य च बहुधा मारुतस्तत्र गन्धं विविधमुद्वहं रसानां चन्दनानां चाधूपानां चैव मूर्छितः प्रववौ सुरभिर्गन्धो विमाने पुष्पके तदा श्यामावदातास्त्रस्तान्याः काश्चित् कृष्णावरङ्गनाः काश्चित् काञ्चनवर्णाङ्घ्यः प्रमदा राक्षसालये तासां निद्रावशत्वाश्च मदनेन च मूर्छितं पद्मिनीनां प्रसुप्तानां रूपमासीद्यथैव हि एवं सर्वमशेषेण रावणान्तःपुरं कपिः ददर्शासु महातेजा न ददर्श च जानकीं निरीक्षमाणश्च तदा ताः स्त्रियः स महाकपिः जगामामहतीं चिन्तां धर्मसाध्वसशङ्कितः परदारावरोधस्य प्रसुप्तस्य निरीक्षणम् इदं खलु ममात्यर्थं धर्मलोपं करिष्यति न हि मे परदाराणां दृष्टिर्विषयवर्तिनी अयं चात्रा मया दृष्टः परदारापरिग्रहः तस्या प्रादुरभूच्चिन्ता पुनरन्या मनस्विनः निश्चितैकान्तचित्तस्य कार्यनिश्चयदर्शिनी कामं दृष्ट्वा मया सर्वा विश्वस्ता रावणस्त्रियः न हि मे मनसः किञ्चित् वैकृत्यामुपपद्यते मनो हि हेतुः सर्वेषाम् इन्द्रियाणां प्रवर्तने शुभाशुभा स्वस्थासु तच्छ मे सुव्यवस्थितं नान्यत्र च मया शक्या वैदेही परिमार्गितुं श्रियो हि श्रीषु दृश्यन्ते सर्वथा परिमार्गिणे यस्या सत्त्वस्य या योनिस्तस्यां तत् परिमृग्यते स शक्या प्रमदा नष्टा मृगेषु परिमार्गितुं तदिदं मार्गितं तावच्छुद्धेन मनसा मया रावणान्तःपुरं सर्वं दृश्यते न च जानकी देवगन्धर्वकन्याश्च नागकन्याश्च वीर्यवान् अवेक्षमाणो हनुमान् नैवापश्यत जानकीं तामपश्यन् कपिस्तत्र पश्यंश्चान्यावरस्त्रियः अपक्रम्य तदा वीरः प्रध्यातुमुपचक्रमे स भूयस्तु परं श्रीमान् मारुतिर्यत्नमास्थितः आपानभूमिमृत्सृज्य तां विचेतुं प्रचक्रमे। तत्सदिति श्रीमद्रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे पानभूमिविजयो नाम 11 सर्गः। अथ 12 सर्गः। हनुमद्विषादः। स तस्य मध्ये भवनस्य मारुतिर्लतागृहांश्चित्रगृहान् निशागृहान् जगाम सीतां प्रतिदर्शनोत्सुको न चैव तां पश्यति चारुदर्शनां स चिन्तयामास ततो महाकपिः प्रियामपश्यन् रघुनन्दनस्य तां ध्रुवं न सीता ध्रियते यथा नामे च विचिन्वतो दर्शनमेति मैथिली सा राक्षसानां प्रवरेण जानकी स्वशीलसंरक्षणतत्परा सती अनेन नूनं प्रतिदुष्टकर्मणा हता भवेदार्यपथे वरे स्थिता
रूपा विकृता विवर्चसो महानना दीर्घविरूपदर्शनाः समीक्षसा राक्षसराजयोषितो भयाद्विनष्टा जनकेश्वरात्मजा सीतामदृष्ट्वा ह्यनवाप्य पौरुषं विहृत्य कालं सह वानरैश्चिरं न मेऽसि सुग्रीवसमीपगा गतिः सुतीक्ष्णदण्डो बलवांशवानरः दृष्टमन्तःपुरं सर्वं दृष्टा रावणयोषितः न सीता दृश्यते साध्वी वृथा जातो मम श्रमः किं नु मां वानराः सर्वे गतं वक्ष्यन्ति सङ्गताः गत्वा तत्र त्वया वीरा किं कृतं तद्वदस्वनः अदृष्ट्वा किं प्रवक्ष्यामि तामहं जनकात्मजां ध्रुवं प्रायुमपैष्यन्ति कालस्याव्यतिवर्तने किं वा वक्षति वृद्धश्च जाम्बवानङ्गदश्च सः गतं पारं समुद्रस्य वानराश्च समागताः अनिर्वेदश्रियो मूलम् अनिर्वेदः परं सुखम् अनिर्वेदो हि सततं सर्वार्थेषु प्रवर्तकः करोति सफलं जन्तोः कर्म यत्तत् करोति सः तस्मादनिर्वेदकरं यत्नं चेष्टेऽहमुत्तमं भूयस्तावद्विचेष्यामि न यत्र विचयः कृतः अदृष्टांशा विचेष्यामि देशान् रावणपालितान् आपानशाला विचितास्तथा पुष्पगृहाणि च चित्रशालाश्च विचिता भूयः क्रीडागृहाणि च निष्कुटान्तररथ्याश्च विमानानि च सर्वशः इति सञ्चिन्त्य भूयोऽपि विजेतुमुपचक्रमे भूमिगृहांश्चैत्यगृहान् गृहाति गृहकानपि उत्पतन्न निष्पतंश्चापि तिष्ठन् गच्छन् पुनः पुनः अपावृण्वंश्च द्वाराणि कपाटान्यावघाटयन् प्रविशन्निष्पतंश्चापि प्रपन्ना तनुत्पतन्नपि सर्वमप्यवकाशं च विचचारा महाकपिः चतुरङ्गुलमात्रोऽपि नावकाशः सविद्यते रावणान्तःपुरे तस्मिन् यं कपिर्ना जगामसः प्राकारान्तररथ्याश्च वेदिकाश्चात्यसंशयाः दीर्घिकाः पुष्कराण्यश्च सर्वं तेनावलोकितं राक्षस्यो विविधाकारा विरूपा विकृतास्तदा दृष्टा हनुमता तत्र नतो सा जनकात्मजा रूपेण प्रतिमालोके वरा विद्याधरस्त्रियः दृष्टा हनुमता तत्र नतो राघवनन्दिनी नागकन्यावरारोहाः पूर्णचन्द्रनिभाननाः दृष्टा हनुमता तत्र नतु सीता सुमध्यमा प्रमथ्या राक्षसेन्द्रेण नागकन्याबलाधृताः दृष्टा हनुमताः तत्र न सा जनकनन्दिनी सोपश्यं सा महाबाहुः पश्यंश्चान्यावरस्त्रियः विषसादा मुहुर्धीमान् हनुमन्मारुतात्मजः उद्योगं वानरेन्द्राणां प्लवनं सागरस्य च व्यर्थं वीक्ष्यानिलसुतं चिन्तां उपागमत् अवतीर्या विमानाश्च हनुमन्मारुतात्मजः चिन्तामुपजगामाथा शोकोपाहतचेतनः। तत्सदिति श्रीमद्रामायणे वाल्मीकिआदिकाव्ये सहस्रिकायां संहितायां सुन्दरकाण्डे हनुमद्विषादयो नाम 12 सर्गः।